मम प्रियाः देशवासिनः नमस्कारः। भवन्तः सर्वे लॉकडाउन इति संचाररोधे मन की बात मनोगतं शृण्वन्ति। अस्य मनोगतस्य कृते सम्प्राप्यमाणा परामर्श दूरभाषाकारणानां संख्या सामान्यतः अनेकधा अधिकास्ति। अनेकान् विषयान् स्वस्मिन् समाकलय्य भवतामिदं मनोगतं मम पार्श्वे आगतम्। मया प्रयतितं यदहम् एतान् विषयान् अधिकाधिकान् पठेयं शृणुयाम च। भवतां वृत्तेभ्यः अनेके तादृशाः पक्षाः अवगताः येनाम दुष्करेऽस्मिन् संघर्षमये काले सरलतया अवधातुं नैव शक्यन्ते। नूनं समीहे यत् संघर्षमयेऽस्मिन् काले प्रसार्यमाणे मनोगते तान् एव कांश्चन पक्षान् भवद्भ्यः देशवासिभ्यः संविभाजयेयम्। सखायः, कोरोना विरोधि भारतीयं युद्धं वस्तुतस्तु पीपुल ड्रिवेन इति जनसञ्चालितमस्ति। भारते कोरोना विरोधि युद्धं जनाः सञ्चालयन्ति, भवन्तः प्रवर्तयन्ति, जनैः सम्भूय शासनं प्रशासनं च सञ्चालयतः। भारत सदृशः विशालोऽयं देशः यो हि विकासार्थं सततं प्रयतते निरधनतां विरुध्य निर्णायक संघर्षं विदधाति। अस्य पार्श्वे कोरोना विषाणुना योद्धुं तं च जेतुम् अयमेव पन्था। तथा च वयं सौभाग्यशालिनः यत् साम्प्रतम् अशेष देशः देशस्य प्रत्येकमपि नागरिकः प्रतिजनं च अस्य युद्धस्य योद्धा अस्ति, अस्य युद्धस्य नेतृत्वं करोति। भवन्तः कुत्रचिदपि अवलोकयन्तु, नूनम् अनुभविष्यन्ति यत् भारतीयं युद्धं जनसञ्चालितमस्ति। यदा अशेषमपि विश्वम् अस्याः महामार्याः संकटेन संघर्षनिरतं वर्तते, भविष्यति काले यदा एतद् विषयिणी चर्चा भविता, एतत् प्रतिरोधस्य पद्धति सम्बद्धा च चर्चा भविता। दृढं विश्वसिमि यत् भारतस्य अस्य जनसञ्चालितस्य संघर्षस्य चर्चा नूनं भविता। सम्पूर्णेऽपि देशे प्रतिप्रतोलि सर्वत्र साम्प्रतं जनाः अन्योन्य साहाय्यार्थम् अग्रेसृताः सन्ति। निर्धनानां कृते भोजनं भवतु तत् भोजन सामग्री वा संचाररोधस्य अनुपालनं, चिकित्सालयानां व्यवस्था भवतु वा चिकित्सकीयानाम् उपकरणानां देशेव निर्माणं स्याद्वा, सम्प्रति पूर्णोऽपि देशः एकमेव लक्ष्यम् एकामेव दिशं संलक्ष्य युगपदेव अग्रे सरति। करताडनं, स्थालिवादनं, दीपानां सिक्थवर्तिकानां च प्रज्वालनम्, एतैः कार्यैः ते भावाः समुत्पादिताः, सा भावना जनानां मनस्सु जाता येन देशवासिनः किञ्चित् किञ्चिदपि कर्तुं निर्णीतवन्तः। एते भावाः प्रत्येकमपि प्रेरितवन्तः। भवतु नाम पुरं वा ग्रामः, एवं प्रतीयते यथा देशे कश्चन बृहत्तमः महायज्ञः प्रवर्तते, यस्मै स्वीयं योगदानमर्पयितुं प्रत्येकमपि जनः समुत्साही दृश्यते। अस्मदीयान् कृषक भगिनी भ्रातॄन् एव अवलोकयन्तु। एकतः ते अस्यां महामार्यां निजक्षेत्रेषु अहर्निशं परिश्रमन्ते, युगपदेव एवमपि चिन्तयन्ति यत् देशे न कश्चन अपि क्षुधितः एव शयीत। प्रत्येकमपि स्वीय सामर्थ्यानुसारं युद्धमिदं युध्यते। कश्चन स्वीयं भाटकं नैवादत्ते तर्हि कश्चन नैजं पूर्णमपि सेवानिवृत्तिवेतनम् आहोस्वित् पुरस्कार राशिमेव पीएम केयर्स इति प्रधानमन्त्रिणः कोषाय ददाति। कश्चन स्वीय क्षेत्रस्य सर्वमपि शाकादिजातं दानवृत्त्या ददाति, तर्हि अपरत्र कश्चन अपरः प्रतिदिनं सहस्रशो निर्धनेभ्यः निःशुल्कं भोजनं परिवेषयति। कश्चन मुखाच्छादकानि निर्माति। कुत्रचिच्च अस्मदीयाः श्रमिकाः भगिनी भ्रातरो यत्र विद्यालयीय भवनेषु क्वेरंटाइन इति संगरोधे निवसन्ति, तानि धातुचूर्णे लेपयन्ति रञ्जयन्ति च। मित्राणि, अन्येषां सहायतायै भवद्भिः हृदये आलोडमानः यद्भावः वर्तते, स हि कोरोनां विरुध्य भारतस्य संघर्षं प्रबलं करोति।
असावेव भावः यथार्थेषु एतत् संघर्षं जनसञ्चालितं करोति। अस्माभिः दृष्टं यद् विगतेषु वर्षेषु अस्माकं देशे एषः भावः उत्पन्नः सततं च दृढत्वं याति। प्रत्युत कोटिभिः जनैः वात्यर्थ साहाय्य त्यागः भवेत्। लक्षैः वरिष्ठ नागरिकैः रेल यात्रार्थ साहाय्य त्यागो वा स्वच्छ भारताभियानस्य नेतृत्वं भवेत्। शौचालय निर्माणं वा ईदृशाः अगणिताः विषयाः सन्ति। एतैः वृत्तैः ज्ञायते यद्वयं सर्वे अस्माकं मनांसि चैकेन सुदृढेन सूत्रेण आविष्टाः सम्भूय च देशाय किमपि कर्तुं प्रेरिताः। मम प्रियाः देशवासिनः, अहं विनम्रतया बहुवादरेण च अद्य 30-उत्तरैकशतकोटिमितानां देशवासिनां भावनामेनां शिरसा नमामि। भवन्तः स्वीय भावनया रुचिपुरस्सरं समयानुसारेण च देशाय किमपि कर्तुमिच्छन्ति चेत् तर्हि सर्वकारेण एतस्य कृते एकं डिजिटल इति अन्तर्जालीयं पटलम् उपकल्पितम्। अस्याभिधानं covidwarriors.gov.in इत्यस्ति। अहम् आवर्तयामि covidwarriors.gov.in इति। सर्वकारेण एतत् पटलमाध्यमेन सर्वासामपि सामाजिक संस्थानां स्वयंसेवकाः, जनसमाजस्य प्रतिनिधयः, स्थानीय प्रशासनं च परस्परं सम्बद्धीकृतमस्ति। अत्यल्प समये एतत् पटलेन सपादैककोटिजनाः संयुक्ताः। एतेषु चिकित्सकैः, परिचारिकाभिः, आशा ANM भगिनीभिः, अस्माकं NCC अपि च NSS मित्रैः, भिन्न क्षेत्रेभ्यश्च अनेकैः व्यवसायिभिः एषः आत्मीयपटलत्वेन अङ्गीकृतः। एते जनाः संकट प्रबन्धन योजनाकारैः साकम् आपूर्तिकार्येषु साहाय्यं कुर्वन्ति। भवन्तोऽपि covidwarriors.gov.in इत्येतेन संयोज्य कोविड योद्धिरूपेण देशसेवां कर्तुं पारयन्ति। मित्राणि, प्रत्येकं कठिनपरिस्थितिः संघर्षं च किमपि शिक्षयति, मार्गदर्शनं करोति, कासाञ्चन सम्भावनानां मार्गं प्रदर्शयति, केषाञ्चन लक्ष्याणां च दिशासूचनं करोति। अस्यां परिस्थितौ भवद्भिः देशवासिभिः या संकल्प शक्ति प्रदर्शिता अस्ति तया भारते नूतन परिवर्तनस्य समारम्भः जातः। अस्माकं व्यवसायाः, कार्यालयाः, शिक्षण संस्थानानि, चिकित्सा क्षेत्रं च प्रत्येकमपि नूतनं प्राविधिक परिवर्तनम् अनुसरति। प्राविधिक संदर्भे तु वस्तुतः प्रतीयते यत् देशस्य प्रत्येकं नव प्रवर्तनकर्ता सद्यः उपस्थापित परिस्थित्यनुसारेण किमपि नूतनं परिकल्पयति। मित्राणि, देशं यदा एकदलरूपेण कार्यमाचरति तदा किं भवति इति वयम् अद्यत्वे अनुभवामः। साम्प्रतं केन्द्र सर्वकारः भवेत्, राज्य शासनानि वा भवेयुः, एतेषां प्रत्येकं विभागः, संस्थानं च जनसाहाय्यार्थं सम्भूय पूर्णजवेन कार्यं सम्पादयन्ति। अस्माकं वैमानिक क्षेत्रस्य कर्मकराः, रेल विभागीयाः वा कर्मचारिणः सर्वे अहर्निशं परिश्रमं कुर्वन्ति, येन देशवासिनां समस्याः स्वल्पाः भवेयुः। भवत्सु अत्यल्पेभ्यः एव जनेभ्यः ज्ञातं स्यात् यत् देशस्य प्रत्येकं क्षेत्रे औषधीनाम् आपूर्तये लाइफलाइन उडान नाम्ना एकं विशेषाभियानं प्रचलति। अस्माकं एतैः मित्रैः अत्यल्प समये देशाभ्यन्तरे 3 लाख किलोमीटर विमान संचालनेन 500 टन मितोप्यधिकानाम् औषधीनाम् आपूर्तिः अशेष देशे सम्पादिता अस्ति। एवमेव अस्माकं रेल मित्राण्यपि संचाररोधे सततं परिश्रमं कुर्वन्ति, येन देशस्य जनसाधारणेभ्यः आवश्यक वस्तूनाम् अभावः नैव भवेत्। अस्य कृते भारतीय रेल विभागः प्रायशः 60 मितेषु मार्गेषु शतोप्यधिकानि पण्ययानानि सञ्चालयति। एवमेव औषधीनाम् आपूर्तये अस्माकं प्रैष विभागीयाः जनाः महत्वाधायी भूमिकां निर्वहन्ति। एतानि सर्वाण्यस्माकं मित्राणि यथार्थेषु कोरोना योद्धारः एव सन्ति। मित्राणि,
प्रधानमंत्री निर्धन कल्याण योजना अंतर्गतम निर्धनानां लेखासु प्रत्यक्षं धनान्तरणं विधीयते। वृद्धावस्था वृत्तिरपि वंटितास्ति। निर्धनेभ्यः मासत्रयस्य कृते निःशुल्कं वातिभाण्डानि भोज्यानां च सुविधाश्चापि दीयन्ते। एतेषु कार्येषु सर्वकारस्य भिन्न विभागानां बैंक क्षेत्रस्य च जनाः एकदलवद् भूत्वा अहर्निशं कार्यं निर्वहन्ति। अहं च देशस्य राज्य सर्वकारान् अभिनन्दामि, ये हि महामारी निवारणे अतिसक्रियां भूमिकां निर्वहन्ति। स्थानीय प्रशासनं राज्य शासनानि च यद् उत्तरदायित्वं सम्भालयन्ति तस्य कोरोना विषाणुं विरुध्य संघर्षे महती भूमिका वर्तते। तेषां परिश्रमः बहु प्रशंसनीयः वर्तते। मम प्रियाः देशवासिनः, अखिल देशे स्वास्थ्य सेवासु युक्तैः जनैः सद्यः अभ्युपगतम् अध्यादेशं प्रति सन्तोषः प्रकाशितः। अस्मिन् अध्यादेशे कोरोना योद्धॄन् विरुध्य हिंसाचरणम्, उत्पीडनम्, आघातकर्तृभ्यश्च अत्यधिक कठोर दण्डस्य प्रावधानं विहितम्। अस्माकं चिकित्सकाः, परिचारिकाः, उपचिकित्सा कार्मिकाः, समुदाय स्वास्थ्य कर्मिणः, अन्ये च जनाः ये देशं कोरोना मुक्तं कर्तुम् अहर्निशं प्रयतन्ते, तेषां रक्षायै पदमिदम् अपरिहार्यमासीत्। मम प्रियाः देशवासिनः, वयं सर्वे अनुभवामः यत् महामारीं विरुध्य संघर्षेऽस्मिन् अस्माभिः स्वीयं जीवनं, समाजः, पारिवेशिक घटनाश्च नूतन मंतव्य परीक्षणार्थम् अवसरत्वेन उपलब्धः। सामाजिक मंतव्येऽपि व्यापकं परिवर्तनं दृश्यते। अद्य स्वीय जीवन संबद्धस्य प्रत्येकं मानवस्य महत्त्वं वयम् अनुभवामः। अस्माकं गृहेषु कार्यकर्तारः भवेयुः, अस्माकम् आवश्यकतानाम् आपूर्त्यर्थं कार्यरताः सामान्याः कर्मकराः, प्रतिवेशापनेषु नियुक्ताः कर्मिणः वा, एतेषां कीदृशी महती भूमिका वर्तते इति वयं साम्प्रतम् अनुभवामः। एवमेव आवश्यक सेवानाम् आपूर्तिकर्तारः, हाटकेषु युक्ताः श्रमिक भ्रातरो भगिन्यः च अस्माकं प्रतिवेशिनः, स्वयं चालकाः, रिक्षा चालकाश्च अद्य वयम् अनुभवामः यत् एतान् विना अस्माकं जीवनं कियत् कठिनं भवितुम् अर्हति। अद्यत्वे सामाजिक माध्यमेषु वयं सर्वे सततं पश्यामः यत् सञ्चाररोधावधौ जनाः स्वीयान् एतान् सहायकान् न केवलं स्मरन्ति, तेषाम् आवश्यकतानां चिन्ताम् अपि कुर्वन्ति, अपि तु तेषां विषये सम्मानपुरस्सरं लेखनमपि कुर्वन्ति। अद्य देशस्य विभिन्न भागेभ्यः चित्राकृतयः दृश्यन्ते यत् जनाः स्वच्छता कर्मेषु पुष्पवर्षां कुर्वन्ति। पूर्वं चैतत्तेषां कार्यं भवद्भिः कदापि नैवाकलितं स्यात्। चिकित्सकाः स्युः, स्वच्छता कर्मिणः वा, अन्येषु वा सेवाकार्येषु युक्ताः जनाः, आरक्षि कार्मिकाश्च, तान् सर्वान् एव प्रति जनसामान्यस्य चिन्तने प्रभूतं परिवर्तनम् आगतम्। पूर्वम् आरक्षि विषये चिन्तनमात्रेण नकारात्मक चिन्तनं विहाय अन्यः भावः नैवागच्छति स्म। अद्य अस्माकम् आरक्षिकर्मिणः निर्धनेभ्यः, अकिञ्चनेभ्यश्च भोजनं प्रयच्छन्ति, औषध वितरणं च कुर्वन्ति। यथा सर्वविधं साहाय्यं प्रदातुम् आरक्षिणः प्रस्तुताः, तेन आरक्षि सेवायाः मानवीयः संवेदनशीलश्च पक्षः अस्माकं सम्मुखं प्रस्तुतः। एतेन अस्माकं मनांसि सर्वथा झङ्कृतानि, हृदयं च गहनतया स्पृष्टमस्ति। अस्मिन् अवसरे जनाः आरक्षिभिः साकं भावनात्मकतया युक्ताः। अस्माकम् आरक्षिकर्मिभिः एषा अवधिः जनसेवावसरत्वेन स्वीकृतः। अहं विश्वस्तोऽस्मि यत् एताभिः घटनाभिः अनागते समये वस्तुतः अति सकारात्मकं परिवर्तनं सम्भाव्यते। अस्माभिश्च एष सकारात्मक भावः कदापि वैपर्यभावे नैव परिवर्तनीयः। मित्राणि, वयं प्रायः प्रकृतिः, विकृतिः, संस्कृतिश्चेति शब्दान् शृणुमः। एतेषां शब्दानाम् आहत्य विचारेण, एतेषाम् अन्तर्हितभावस्य अनुभवेन च जीवनबोधस्य नूतनमेकं द्वारम् अनावृतं भवति। यदि मानवानां प्रकृतिविषये चिन्तयामः तर्हि एतन्ममास्ति, अहमेतस्य उपयोगं करोमि इत्येषः भावः स्वाभाविकः मन्यते। अस्मिन् विषये कोऽपि आक्षेपः न करोति। एषा प्रकृतिः इति कथयितुं शक्यते। परं यन्मम नास्ति, यस्योपरि ममाधिकारः नास्ति, तमहम् अन्येभ्यः आहरामि,
आहृत्य वा प्रयोगं करोमि तर्हि एषा विकृतिः कथयितुं शक्यते। एतेभ्यः परं प्रकृति विकृतिभ्याम् उपरि यदा संस्कारितं मनः चिन्तयति व्यवहरति वा तदा संस्कृतेः दर्शनं भवति। यदा कोऽपि स्वीयाधिकारेण अधिगतः पदार्थः परिश्रमेण वार्जितं वस्तु आत्मनः कृते अधिकावश्यकता वर्तते न्यूना वा अस्य विचारं विना अन्यजनस्य आवश्यकतामभिलक्ष्य आत्मनः चिन्तां विहाय स्वीयाधिकारं विभज्य अन्येषाम् आवश्यकतानां पूर्तिं करोति सा हि संस्कृतिर्भवति। मित्राणि, यदा परीक्षाकालः भवति तदेव एतेषां गुणानां परीक्षणं भवति। भवद्भिः दृष्टं स्यात् यत् भारतेन स्वीय संस्कारानुरूपेण स्वीय चिन्तनानुसारेण अस्माकं संस्कृतेः अनुसारं च अनेके निर्णयाः कृताः। अस्मिन् संकटकाले संसारस्य कृते अनेकेभ्यः समृद्धदेशेभ्यश्च औषधीनां संकटम् अतीव गहनम् अवर्तत। समयेऽस्मिन् यदि भारतं संसाराय औषधिप्रदानं नैव करोति तदापि भारतं दोषित्वेन नैव ख्यापयितुं शक्यते। प्रत्येकं देशः अवगच्छति यत् भारतस्य प्राथमिकता स्वीय नागरिकाणां जीवनरक्षणमस्ति। परं मित्राणि, भारतेन प्रकृतिविकृत्योः अवधानम् उल्लङ्घ्य स्वीय संस्कृतिम् अवेक्ष्य निर्णयः कृतः। अस्माभिः भारतस्य आवश्यकतानां पूर्तये यत्किमपि आचरणीयम् आसीत् तस्य प्रयासस्तु जवीकृतः। परम् अखिल विश्वतः प्रतिध्वन्यमानं मानवताया आह्वानमपि संवेदनया अवधत्तम्। अस्माभिः विश्वस्य प्रत्येकं वञ्चितं प्रति औषधानाम् आपूर्तये दायित्वं सोढम्। मानवतायाश्चैतद्दायित्वं सफलतया सम्पन्नम्। अद्याहं यदा नैकदेशानां राष्ट्राध्यक्षैः दूरभाषेण सम्भाषे तदा ते भारतीय नागरिकाणाम् आभारम् अवश्यं प्रकाशयन्ति। यदा ते कथयन्ति थैंक यू इंडिया, थैंक यू पीपल ऑफ इंडिया, तदा देशस्य गौरवम् इतोप्यधिकतरं जायते। एवमेव साम्प्रतम् अखिल विश्वे भारतस्य आयुर्वेदस्य योगस्य च महत्त्वमपि जनाः विशिष्टभावेन परिभावयन्ति। सामाजिक संचार माध्यमेषु अवलोकयन्तु यत्र जनाः रोग प्रतिरोधक क्षमतायाः संवर्धनार्थम् आयुर्वेदस्य योगस्य च उपयोग विषये चर्चां कुर्वन्ति। कोरोना विषाणोः दृष्ट्या आयुष मंत्रालयेन रोग प्रतिरोधक क्षमतायाः प्रबलीकरणाय च यः परामर्शः प्रसारितः तस्य विषये अहं विश्वस्तोऽस्मि यत् भवन्तः तस्यानुपालनम् अवश्यमेव कुर्वन्तु। कदूष्ण जलस्य आसेवनम् अन्येषां च आयुष मंत्रालयेन प्रसारितानां दिशानिर्देशानां परिपालनेन तेषां स्वीय जीवनचर्यायां समावेशेन च भवन्तः प्रभूतलाभं प्राप्स्यन्ति। मित्राणि, दुर्भाग्यमिदं यद्वयं बहुधा आत्मनः एव शक्तेः समृद्ध परंपरायाः च अभिज्ञानात् अस्वीकृतिं प्रयच्छामः। परं यदा जगतः अपरं राष्ट्रम् एविडेंस बेस्ड रिसर्च इति प्रमाणाधारित अनुसंधानस्य आधारेण तद्वचनं प्रकटयति, अस्माकमेव सूत्रम् अस्मान् शिक्षयति, तदा वयं सहर्षं स्वीकुर्मः। संभवतः अस्य कारणभूतं शतवर्षाणां परतन्त्रतायाः कालखण्डं वर्तते। अनेन कारणेन यदा कदा वयम् आत्मनः शक्तौ नैव विश्वासं कुर्मः, अस्मासु आत्मविश्वासस्य नैयून्यं दृश्यते। अतः वयं निजदेशस्य शोभनाः वार्ताः अस्माकं पारंपरिक सिद्धान्तान् प्रमाणाधारित अनुसन्धानाधारेण च अग्रे समुन्नयनापेक्षया तान् परित्यजामः, हेयं च अवगच्छामः। भारतस्य युवसन्तत्या इदानीं समाह्वानमिदं स्वीकर्तव्यं यथा विश्वेन योगः सहर्षं स्वीकृतः तथैव सहस्रवर्ष पुरातनान् अस्माकम् आयुर्वेद सिद्धान्तान् अपि विश्वम् अवश्यं स्वीकरिष्यति। आम्, एतदर्थं युवसन्तत्या संकल्पः स्वीकरणीयः। अथ च जगदिदं यस्यां भाषायां जानाति तस्यां वैज्ञानिक भाषायाम् अस्माभिः प्रबोधनीयं, किञ्चित् करणीयम्। मित्राणि, एवं तु कोविड-19 इति कारणेन नैकानि सकारात्मकानि परिवर्तनानि दृष्टानि। अस्माकं कार्यपद्धतिः, अस्माकं जीवनशैली, अस्माकं सात्म्येषु च स्वाभाविकरूपेण निजस्थानं निर्मान्ति। भवद्भिः सर्वैः अनुभूतं स्यात्
यद अनेन संकटकालेन कथं पृथक् पृथक् विषयेषु अस्माकं दृष्टिः चेतना च जागरिते। ये प्रभावाः अस्मान् परितः दृश्यन्ते तेषु सर्वादौ मुखावेष्टनधारणं मुखाच्छादनं च वर्तेते। कोरोना कारणेन परिवर्ति स्थितौ मुखावेष्टनमपि अस्माकं जीवनस्य सत्याङ्गं संजायते। अस्माकं सात्म्ये कदापि मुखावेष्टनधारणं नैवासीत्, परमिदानीम् इदमेव प्रचलति। अस्य अयमर्थः नास्ति यत् ये मुखावरणं धारयन्ति ते सर्वे रोगिणः, अपि च यदाहं मुखावरणे वच्मि तदा पुरातनं स्मरणं भवति। भवन्तः अपि जानन्ति, एकः कालः आसीत् यदा अस्माकं देशस्य नैकानि क्षेत्राणि तादृशानि भवन्ति स्म यत्र यदि कश्चन नागरिकः फलं क्रीणाति स्म तदा परितः जनाः पृच्छन्ति स्म यत् गृहे कोऽपि रुग्णो वा, अर्थात् फलम् इत्युक्ते केवलं रुग्णावस्थायामेव खाद्यन्ते। एतादृशी एका धारणा आसीत्। परं कालक्रमेण धारणेयं परिवर्तिता। एवमेव मास्क इति मुखावेष्टन विषयिणी धारणापि परिवर्तमाना अस्ति। भवन्तः अवलोकयिष्यन्ति यत् मुखावेष्टनम् इदानीं सभ्य समाजस्य प्रतीकस्वरूपं भविष्यति। यदि रोगात् स्वस्य सुरक्षा अन्येषां च रक्षा करणीया चेत् मुखावरणं धारणीयम्। मम परामर्शस्तु अस्त्येव प्रोञ्छनं मुखावेष्टनमिति। मित्राणि, अस्माकं समाजे इयम् अपरेका जागरूकता आगता। यदिदानीं सर्वे जनाः जानन्ति यत् सार्वजनिकस्थलेषु निष्ठीवनेन हानिः भवितुं शक्यते। यत्र तत्र कुत्रापि निष्ठीवनं दुष्प्रवृत्तिः वर्तते। इदं हि स्वच्छतायै स्वास्थ्याय च गभीरसमाह्वानं प्रयच्छति। एवम् एकतः पश्यामः यद्वयं सर्वदा समस्यामिमां जानीमः, परमियं समस्या समाजात् समाप्तिं नैव गच्छति स्म। अधुना कालः समागतः, इयं दुष्प्रवृत्तिः अनन्तकालाय समाप्तिं गच्छेत्। कथ्यते च यत् बेटर लेट देन नेवर, विलम्बेन भवतु परं समीचीनमिति। विलम्बेन एव परम् इदानीम् एषा दुष्प्रवृत्तिः त्यक्तव्या। ये विचाराः एकतो मूल स्वास्थ्य स्तरं संवर्धयिष्यन्ति तत्रैव कोरोना संक्रमणस्य निराकरणे साहाय्यमपि करिष्यन्ति। मम प्रियाः देशवासिनः, सुखदः संयोगोऽयं यद् यदाहं भवद्भिः साकं मनोगतमिति विचाराभिव्यक्तिं करोमि तदाद्य अक्षय तृतीयायाः पवित्रं पर्व विद्यते। मित्राणि, क्षय इत्यस्य अर्थः विनाशः, परं यत् कदापि नष्टं न भवति, यत् कदापि समाप्तिं नैव याति तत् अक्षयः वर्तते। निजगृहेषु पर्वेदं वयं प्रतिवर्षं परिपालयामः, परमस्मिन् वर्षे अस्मभ्यम् अस्य विशेष महत्वं वर्तते। अद्यतने कठिने काले अयं तादृशो दिवसोऽस्ति यदस्मान् स्मारयति यदस्माकम् आत्मा भावना अक्षयः स्तौ। दिवसोऽयं स्मारयति यद् भवति नाम काठिन्यं, मार्गे भवन्ति नाम विपत्तयः, भवन्ति नाम रोगाः, परम् एतेषां समेषां निवारणाय मानवीयाः भावनाः अक्षय्याः वर्तन्ते। विज्ञायते यदयमेव दिवसः आसीत् यदा भगवतः श्रीकृष्णस्य, भगवतः सूर्यदेवस्य च आशीर्वादेन पाण्डवैः अक्षयपात्रम् अवाप्तम्। अक्षयपात्रम् अर्थात् तादृशं भाण्डं यस्मिन् भोजनं न कदापि समाप्तिं गच्छति। अस्मभ्यम् अन्नदातारः कृषकाः सर्वदेव देशाय अस्मभ्यम् अनया एव भावनया परिश्रमं कुर्वन्ति। एतेषां परिश्रमेणैव अद्य अस्मभ्यं निर्धनेभ्यः च देशस्य पार्श्वे अक्षय्यः अन्नभण्डारः वर्तते। अस्याम् अक्षय तृतीयायाम् अस्माभिः पर्यावरणस्य, वनानां, नदीनां, सम्पूर्ण पारिस्थितीय तन्त्रस्य च संरक्षण विषयेपि विचारणीयम्। इमानि अस्माकं जीवने महत्वपूर्णां भूमिकां निभालयन्ति। यदि वयम् अक्षय्यताम् इच्छामः चेत् अस्माभिः सर्वादौ इदं सुनिश्चेयं यदस्माकं धरा अक्षया स्यात्। किं भवन्तः जानन्ति यत् अक्षय तृतीयायाः पर्वेदं दानस्य शक्तेः च अवसरः भवति। वयं हृदयस्य भावनाभिः यत्किमपि दास्यामः यथार्थरूपेण तस्यैव महत्वं भवति। महत्वपूर्णमिदं नास्ति यत् वयं किं कियच्च दद्मः,
संकटकालेऽस्मिन् अस्माकं लघीयान् प्रयासः अस्माकं परितः बहुभ्यः साहाय्यं प्रदास्यति। मित्राणि, जैन परंपरायामपि अयं पवित्रो दिवसो वर्तते, यतो हि प्रथम तीर्थंकरस्य भगवतः ऋषभदेवस्य जीवनस्य महत्वपूर्ण दिवसः आसीत्। एवं प्रकारेण जैन समाजः दिवसमेनं पर्वत्वेन परिपालयति। अतः सारल्येन बोध्यमस्ति यदस्मिन् दिने जनाः किमर्थं शुभकार्याणां प्रारम्भं कुर्वन्ति। यतो हि अद्य किमपि नूतनारम्भस्य दिवसो विद्यते, अतो वयं सम्भूय निजप्रयासैः धराम् अक्षय्याम् अविनाशिनीं च कर्तुं संकल्पं स्वीकर्तुं शक्नुमः। मित्राणि, अद्य भगवतो बसवेश्वरस्य जयन्ती अपि वर्तते। सौभाग्यं मे वर्तते यन्मया भगवतो बसवेश्वरस्य स्मृतिभिः सन्देशैः च साकं बहुवारं सम्पृक्तेः ज्ञानस्य च अवसरो लब्धः। देशे जगति च भगवतो बसवेश्वरस्य सर्वेभ्यः अनुयायिभ्यः बसवेश्वर जयन्त्यवसरे बहुशः शुभकामनाः। सखायाः, रमजानस्यापि पवित्रमासः आरब्धः। यदा विगते क्रमे रमजान मासः आमानितः तदा न केनापि विचारितमासीत् यद् ऐषमः क्रमे रमजानावसरे एतावन्ति संकटानि अपि प्रतिकर्तव्यानि भविष्यन्ति। किन्तु अधुना यदा विश्वस्मिन् विश्वे संकटमिदं समापन्नमेव तदा अस्माकं पुरस्ताद् अवसरोऽस्ति रमजानमिदं वयं सद्भावना, संवेदनशीलता, संयम सेवा भावानां प्रतीकत्वेन करवाम। क्रमेऽस्मिन् वयं पूर्वतोपेक्षया अधिकाम् उपासनां करवाम, येन ईदागमनात् प्रागेव विश्वमिदं कोरोनातः मुक्तं भवेत्। तथा च वयं पूर्वकालमिव हर्षोल्लासेन ईद पर्व आयोजयेम। दृढं विश्वसिमि यत् रमजान दिनेषु स्थानीय प्रशासनस्य दिशानिर्देशान् अनुपालयन्तः वयं कोरोना विरोधिनं संघर्षमिमं दृढतरं विधास्यामः। मार्गेषु, विपणिषु, वीथिषु च दैहिकान्तरालस्य नियमानुपालनं साम्प्रतं परमावश्यकम्। अहम् अद्य तेभ्यः सर्वेभ्यः समुदाय नेतृभ्यः अपि आभारं प्रकटयामि ये द्विगज मितान्तरालं गृहात् बहिर्गमनं च अभिलक्ष्य जनान् जागरूकान् कुर्वन्ति। सत्यमेव कोरोना महामारी क्रमेऽस्मिन् भारतोपेते अशेष जगति उत्सवानाम् आयोजनस्य रंगरूपं स्वरूपं चैव परावर्तितवती। नातिचिरं विगतेषु दिनेषु अस्माकमपि बिहु, बैसाखी, पुथंडु, विशु, ओडिया नूतनवर्ष सदृशाः उत्सवाः समागताः। वयं दृष्टवन्तः यत् जनाः केन प्रकारेण गृहेषु एव स्थित्वा अतितरां सरलरीत्या समाजं च प्रति शुभचिन्तनेन साकम् एतान् उत्सवान् आयोजितवन्तः। सामान्यतया ते एतान् समुत्सवान् निजैः मित्रैः कौटुम्बिकैः च साकं पूर्णोत्साहेन हर्षोल्लासेन च आयोजयन्ति स्म। गृहात् बहिः निर्गत्य स्वीयां प्रसन्नतां संविभाजयन्ति स्म। परं च क्रमेऽस्मिन् प्रत्येकमपि संयमेन व्यवहृतवत्। लॉकडाउन इति संचाररोधस्य नियमानुपालनम् अकरोत्। वयं दृष्टवन्तः यत् अस्मिन् क्रमे अस्मदीयाः ख्रिस्टीय सखायः ईस्टर इत्युत्सवमपि गृहे एव आयोजितवन्तः। नैजं समाजं स्वीयं देशं च प्रति एतद् दायित्वनिपालनं हि अद्यत्वे अतितराम् आवश्यकम्। तदेव वयं कोरोना प्रसारम् अवरोद्धुं सफलाः भविष्यामः। कोरोना सदृशीं वैश्विक महामारीं निरस्तां करिष्यामः। मम प्रियाः देशवासिनः, अस्याः वैश्विक महामार्याः प्रवर्तितेऽस्मिन् संकटे भवतां परिवार सदस्यत्वेन तथा च भवन्तः सर्वेपि मम कुटुम्बजनाः सन्ति इति कृत्वा केषाञ्चन संकेतानां परामर्शानां च प्रदानं हि मम दायित्वमपि भवति। मम देशवासिनः, भवतः अहं साग्रहं निवेदयामि, वयम् ईषदपि अत्यात्मविश्वासं नैव सन्धारयेम, न मनागपि विचारयेम यत् अस्माकं नगरे, अस्मदीये ग्रामे, अस्माकीनायां वीथ्यां, अस्मदीये कार्यालये वा साम्प्रतं यावत् कोरोना विषाणु नैव सम्प्राप्तः, अतः नेतः परं सम्प्राप्स्यति इति। पश्यन्तु, एतादृशं त्रुटिं कदापि नैवाचरन्तु। जगतः अनुभवः अस्मान् सुबहु निर्दिशति। तथा च अस्मदीये परिवेशे तु पौनः पुनिकं कथ्यते, अवधानम् अपास्तं दुर्घटना घटिता। सावधानी हटी तो दुर्घटना घटी इति।
अवश्यं स्मरन्तु अस्मदीयाः पूर्वजाः एतेषां विषयाणां कृते अस्मभ्यं समीचीनतरं मार्गदर्शनं कृतवन्तः। ते उक्तवन्तः अग्निः शेषं ऋणः शेषं व्याधिः शेषं तथैव च पुनः पुनः प्रवर्धेत तस्मात् शेषं न कारयेत्। अर्थात उपेक्षा पुरस्सरं त्यक्तः अग्निः ऋणं व्याधिः च प्राप्ते सत्यवसरे पुनः एधित्वा संकटं जनयन्ति। अतः एतेषां पूर्णोपचारः अतितराम् आवश्यकः। अतएव अत्युत्साह कारणात् स्थानीय स्तरे कुत्रचिदपि किंचिदपि अनुत्तरदायित्वं नैव स्यात्। अस्य सर्वदेव अस्माभिः विशेषावधानं नूनमेव संधारणीयम्। तथा च पुनरेकवारं कथयामि 2 गज मितांतरालं धारयन्तु, आत्मानं स्वस्थं स्थापयन्तु। 2 गज दूरी बहुत है जरूरी। भवतां सर्वेषाम् उत्तम स्वास्थ्यं कामयमानः स्वीयं निवेदनम् अत्रैव पूर्णतां नयामि। यदा भाविनः मनोगतस्य अवसरे मिलेम तदा अस्याः वैश्विक महामार्याः मुक्तिवृत्तानि संपूर्ण संसारात् आगच्छेयुः। मानवजातिः एतेभ्यः संकटेभ्यः निर्गच्छेत्। अनया प्रार्थनया सहैव भवतां सर्वेषां भूरिशो धन्यवादाः।